एकादशस्कन्धः अथ त्रयोविंशोऽध्यायः 23rd chapter from sloka 1. बादरायणिरुवाच स एवमाशंसित उद्धवेन भागवत मुख्येन दाशार्हमुख्यः सभाजयन् नृत्यवचो मुकुन्दः तमामभाषे श्रवणीय वीर्यः श्रीभगवानुवाच बार्हस्पत्यस वै नात्र साधुर्वै दुर्जनेरितैः दुरुक्तैर्भिन्नमात्मानं यः समाधातुमीश्वरः न तथा तप्यते विद्धः पुमान् बाणैः सुवर्मगैः यथा तुदन्ति वर्मस्था ह्यसतां परुषेशवः कथयन्ति महत्पुण्यम् इतिहासमिहोद्धव तमहं वर्णयिष्यामि निबोधतु समाहितः केनचिद् भिक्षुणा गीतम्
परिभूतेन दुर्जनैः परिभूतेन दुर्जनैः केनचित् भिक्षुनागीतं परिभूतेन दुर्जनैः वरताधृतियुक्तेन विपाकं निजकर्मणा वरताधृतियुक्तेन विपाकं निजकर्मणा स्मरताधृतियुक्तेन विपाकं निजकर्मणा केनचित् भिक्षुनागीतं परिभूतेन दुर्जनैः स्मरताधृतियुक्तेन विपाकं निजकर्मणा अवन्तिषु द्विजः कश्चित् आसीदाढ्यतमस्विया वार्तावृत्तिः कदर्यस्तु कामी लुब्धोति कोपणः वार्तावृत्तिकदर्यस्तु कामी लुब्धोति कोपणः वार्तावृत्तिकदर्यस्तु कामी लुब्धोति कोपणः अवन्तिषु कश्चित् आसीदाढ्यतमस्विया वार्तावृत्तिकदर्यस्तु कामी लुब्धोति कोपणः ज्ञातयोऽतितयस्तस्य वाङ्मात्रेणापि नार्चिताः शून्यावसत आत्मापि काले कामैरनर्चितः दुःशीलस्य कदर्यस्य द्रुह्यन्ते पुत्रबान्धवाः दारादुहितरो मृत्या विषन्नानाचरन् प्रियम् दुःशीलस्य कदर्यस्य द्रुह्यन्ते पुत्रबान्धवाः दारादुहितरो मृत्या विषन्नानाचरन् प्रियम् तस्यैवं यक्षवित्तस्य च्युतस्य उभयलोकतः धर्मकामविहीनस्य शुक्रुदुः पञ्चभागिनः तस्यैवं यक्षवित्तस्य च्युतस्य उभयलोकतः धर्मकामविहीनस्य शुक्रुदुः पञ्चभागिनः तदवध्यानविस्त्रस्त पुण्यस्कन्धस्य भूरिदा
तदवद्यानविश्रस्य पुण्यस्कन्धस्य भूरिता तदवद्यानविश्रस्य पुण्यस्कन्धस्य भूरिता अर्थोऽप्यगच्छन् निधनं बह्वायास परिश्रमः अर्थोऽप्यगच्छन् निधनं बह्वायास परिश्रमः अर्थोऽप्यगच्छन् निधनं बह्वायास परिश्रमः तदवद्यानविश्रस्य पुण्यस्कन्धस्य भूरिता अर्थोऽप्यगच्छन् निधनं बह्वायास परिश्रमः यातयो जगृहुः किञ्चिदस्य व उद्धव दैवद कालद किञ्चित् ब्रह्मबन्धो निपार्थिवात् स एवं द्रविणे नष्टे धर्मकामविवर्जितः उपेक्षितश्च स्वजनैः चिन्तामापदुरत्ययाम् सदैवं द्रविणे नष्टे धर्मकामविवर्जितः उपेक्षितश्च स्वजनैः चिन्तामापदुरत्ययाम् तस्यैवं ध्यायतो दीर्घं नष्टरायः तपस्विनः खिद्यतो बाष्पकण्ठस्य निर्वेदः सुमहानभूत् तस्यैवं ध्यायतो दीर्घं नष्टराजस्तपस्विनः क्षितिजतो बाष्पकण्ठस्य निर्वेदः सुमहानभूत् न चायेदमहो कष्टं वृथात्मा मे अनुतापितः न धर्माय न कामाय यस्यार्थाय स ईदृशः धर्माय कामाय यस्यार्थाय न धर्माय न कामाय यस्यार्थाय ईदृशः धर्माय न कामाय यस्यार्थाय ईदृशः रायेणार्था कदर्यानां न सुखाय कदाचन न
इह चात्मोपतापाय मृतस्य नरकाय च यशो यशस्विनां शुद्धं श्लाघ्याये गुणिनां गुणाः लोभः स्वल्पोऽसितान् हन्ति शिवत्रो रूपमिवेप्सितम् अर्थस्य साधने सिद्धे उत्कर्षे रक्षणे व्यये अर्थस्य साधने सिद्धे उत्कर्षे रक्षणे व्यये अर्थस्य साधने सिद्धे उत्कर्षे रक्षणे व्यये नाशोपभोग आयासः त्रासश्चिन्ता भ्रमो नृणाम् तेयं हिंसानृतं दम्भः कामक्रोधस्मयो मदः भेदो वैरम् अविश्वासः संस्पर्धा व्यसनानि च एते पञ्चदशानर्था हि अर्थमूला मता नृणाम् एते पञ्चदशानर्था हि अर्थमूला मता नृणाम् एते पञ्चदशानर्था हि अर्थमूला मता नृणाम् तस्मात् अनर्थमर्थाख्यं श्रेयोर्थे दूरतस्य जेत् तस्मादनर्थमर्थाख्यं श्रेयोर्थे दूरतस्य जेत् तस्मादनर्थमर्थाख्यं श्रेयोर्थे दूरतस्य जेत् एते पञ्चदशानर्था यर्थमूलम् तस्मादनर्थमर्थाख्यं श्रेयोर्थे दूरतस्य जेत् भिद्यन्ते भ्रातरो दाराः पितरः सुहृदस्तथा भ्रातरो दाराः पितरः सुहृदस्तथा भिद्यन्ते भ्रातरो दाराः पितरः सुहृदस्तथा एका स्निग्धा काकिनिना
सद्यः सर्वे रयकृताः एका स्निग्धा कामिना सद्यः सर्वे रयकृताः एका स्निग्धा कामिना सद्यः सर्वे रयकृताः भिद्यन्ते भ्रातराधाराः पितरस्सुहृदस्तथा एका स्निग्धा कामिना सद्यः सर्वे रयकृताः श्री हरये नमः श्री हरये नमः श्री हरये नमः